अष्टाध्यायाष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते सप्तास्वरधमारूढं प्रचंदं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं ब्रह्मितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुञ्च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्कासं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं विश्वेशं विश्वकर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाधं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पते नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रवेद्दिने सप्तजन्म भवेद् रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये च जन्ति रवेर्दिने नव्यादिशोकधारिर्ध्यं सूर्यलोकं संगच्छति इति सूर्याष्टकं सम्पूर्णम्।